मेः स्वस्ति नो बृहस्पतिर्दधातु भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम क्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवा दूषस्तनोभिर्व्यसेमहि देवहितं जदायुः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि यतो यतः समीह ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितर्दुरितानि पराशुव यद्भद्रं तन्न आशुव हरिः ॐ शान्तिः शान्तिः सुशान्तिर्भवतु।